इत परम आग्नेयाधिकरण आग्नेयो अष्टाकपालः अमावास्यायां च पौर्णमास्यां च अच्युतो भवति इति वाक्यं वर्तते। अत्र आग्नेय शब्दः नामधेयं वा गुणविधिर्वा इति विचारः क्रियते। अस्माभिः पूर्वमेव उक्तं यत् अस्मिन् पादे पदविशेषाणां नामधेयत्वं प्रतिपाद्यते। तद् अपवादेन क्वचित् गुणपरत्वमपि पदविशेषस्य उच्यते, न केवलं तत् पदविशेषस्य गौणत्वादिकमपि अग्रे उच्यते। अतः विद्युद्देशगत फलपद व्यतिरिक्त पदविशेष प्रामाण्य निरूपणं पादार्थः इति तिष्ठति। प्रकृते अधिकरणे आग्नेय शब्दः गुणविधिर्वा कर्मनामधेयं वा इति विचारः क्रियते। अत्र अग्निः मन्त्रवर्णादेव प्राप्तः इति कृत्वा आग्नेयपदं नामधेयम् इत्युच्यते। कोऽयं मन्त्रवर्णः इति चेत् अग्निर्मूर्धा दिवकृत्पतिः पृथिव्या अयम् इति मन्त्रः। आग्नेय इष्टौ अग्निदेवता प्रापकः मन्त्रः अग्निर्मूर्धा दिवः ककुति इति मन्त्रः इति पूर्वपक्षी मन्यते। सिद्धान्ती तावत् आग्नेयः इति तद्धितेन अग्नेः प्राप्तिः इति वदति। अत्र सिद्धान्तः यदा आग्नेयो अष्टाकपालः अमावास्यायां च पौर्णमास्यां च अच्युतो भवति इति वाक्यमस्ति। तत्र पुरोडाशः भवति इत्यस्ति। पुरोडाशः भवति चेत् भावना आक्षिप्यते, पुरोडाशं भावयति इति। पुरोडाशः यथा भवति तथा अन्यः भावयति, एवञ्च पुरोडाशकर्मिका भावना अत्र विधीयते इति चेत् तत्र पृच्छति पुरोडाशः मन्त्रं नापेक्षते। पुरोडाशकरणे मन्त्रः करणत्वेन अयोग्यः, तर्हि किं कर्तव्यम् इति चेत् अग्निर्मूर्धादिवकुति इति मन्त्रः देवतां कल्पयति। कुत्र देवतां कल्पयति? न पुरोडाशे कल्पयति, उपांशियाजे कल्पयति। उपांशियाजे देवता नास्ति, वागुंशयाजमन्तरा यजति इति वर्तते। तत्र उपांशियाजः यागः, यागस्तु देवतां विना अनुपन्नः, पुरोडाशस्तु देवतां नापेक्षते। उपांशियाजे इव मन्त्रस्य देवता अस्तु, उपांशुयाजे अयं मन्त्रः देवतां कल्पयति इति तत्रोच्यते। उपांशुयाजसन्निधौ अन्ये मन्त्राः देवताकल्पकाः सन्ति
इदं विष्णुर विचक्रमे इति विष्णु देवता कल्पक मंत्र एवं प्रजापति देवता कल्पक मंत्र अग्निशोभा देवता कल्पक मंत्र उपांशियाजे वर्तते उपांशियाजे विकल्पेन एते त्रयः देवता भवन्ति परंतु अग्निर्मूर्धा इति मंत्रः उपांशियाजे देवता कल्पकः न भवति तर्हि पुरोडाशे देवता कल्पकोऽपि न भवति अत्रापि उपांशियाजे देवता कल्पकः यः मंत्रः तद्वत् नायं मंत्रः तत्रापि देवतां न कल्पयति पुरोडाशेऽपि देवतां न कल्पयति अयं मंत्रः अस्तु इंद्र ऊर्ध्वः अध्वरः इति आघारम् आघारयति इति वाचनिकः विनियोगः यथा भवति तथा अत्र भवति वा इति चेत् तदपि नास्ति इंद्र ऊर्ध्वोऽध्वर इति आघारम् आघारयति इति वाचनिकः विनियोगः दृश्यते वचनादेव अस्य मन्त्रस्य आघारे विनियोगः उक्तः तद्वत् अग्निर्मूर्धा इति मन्त्रेण पुरोडाशं कुर्यादिति विनियोगापि नास्ति मास्तु पुरोडाशाङ्गत्वं मन्त्रस्य अष्टाकपालकर्मकभावनाङ्गत्वं भवतु इति चेत् अष्टाकपालः इति अष्टसु कपालेषु संस्कृतः पुरोडाशः अष्टाकपालः इति भवति तत्र संस्कारविशिष्टः पुरोडाशः अष्टाकपालशब्देन उच्यते तस्मिन् संस्कारे मन्त्रापेक्षा भवति संस्कारस्तु मन्त्रापेक्षा भवितुमर्हति किल इति चेत् प्रकरणात् अयं मन्त्रः अग्निर्मूर्धा इति मन्त्रः अष्टाकपाल कर्मक भावनाङ्गमिति उच्यते चेत् उपांशियाजाङ्गमपि भवतु प्रकरणस्य उपांशियाजस्य अष्टाकपालस्य च अविशिष्टत्वात् इति वदति अत्र पृच्छति क्रमेण मन्त्रस्य अङ्गत्वं लभ्यते इति अयमाशयः येन क्रमेण प्रधानं पठितं तेन क्रमेण मन्त्रः पठितश्चेत् क्रमिकपठितानां प्रधानानां तेनैव क्रमेण पठिताः मन्त्राः अङ्गम् इति ब्रूमः इति पूर्वपक्षः तत्र वदति ब्राह्मणपाठक्रमः वर्तते ब्राह्मणपाठक्रमः कः इति चेत् प्रथमतः आग्नेयवाक्यमस्ति अनन्तरम् उपांशुयाजवाक्यमस्ति अतः प्रथमतः पठितः अयं मन्त्रः ब्राह्मणपाठेन अष्टाकपालाङ्गमेव इति तत्र वदति मन्त्रक्रमः ब्राह्मणपाठक्रमात् बलीयान् इति पञ्चमाध्याये उक्तमस्ति न्यायप्रकाशेऽपि इदं विस्तरेण उक्तमस्ति ब्राह्मणपाठक्रमापेक्षया मन्त्रपाठक्रमः बलवान् इति एवञ्च मन्त्रपाठक्रमः यदि स्वीक्रियते तर्हि आग्नेय अष्टाकपालाङ्गत्वम्
आग्ने अष्टाकपालांगत्वं अस्य मंत्रस्य न भवति, अतः मंत्रेण देवता प्राप्ता इति वक्तुं न शक्यते इति तत्प्रख्यन्यायः अत्र न प्रसरति। अग्निदेवतायाः मंत्रेण प्राप्तिः इति वक्तुं न शक्यते इति कृत्वा आग्नेयपदेनैव अग्निदेवतायाः प्राप्तिरिति वक्तव्यम्। एवञ्च यदाग्नेयवाक्ये अष्टाकपाल द्रव्य अग्निदेवता विशिष्ट भावना विधीयते इत्येव स्वीक्रियते। अत्र किञ्चित् प्रमेयं वक्तव्यम्। अग्निदेवता विशिष्ट अष्टसु कपालेषु विशिष्टः अष्टसु कपालेषु संस्कृत पुरोडाशः भवति। एवञ्च अग्निदेवताक पुरोडाश विशिष्ट यागः विधीयते इति वदन्ति। परन्तु खण्डदेवाचार्य मते प्राथमिक बोधे सर्वेषां पदार्थानां भावनायामेव अन्वयस्य उक्तत्वात् आग्नेयः इत्यस्य अग्निदेवताक पुरोडाशः सूक्तः विषोः इति सूत्रम्। अग्निदेवताक पुरोडाशः इति अर्थवर्णने क्रियमाणेऽपि अग्निदेवताया साक्षात् भावनायाम् अन्वयः। अग्निदेवता विशिष्ट अष्टाकपाल पुरोडाश विशिष्ट भावना विधीयते इत्येव एतेषाम् अभिप्रायः। तत्र द्रव्यदेवता सम्बन्धः नाम द्रव्यदेवता उभयविशिष्टा भावना इति प्रथमता प्रतीयते। द्रव्यदेवता उभयवैशिष्ट्यम् भावनायाम् यागमन्त्रेण न भवति। यागम् विना द्रव्यदेवतयोः कथम् एकत्र सम्बन्धः? एवञ्च अच्युतो भवति इत्यत्र भूधातुना यागो लक्ष्यते। सकलविशेषणविशिष्ट यागभावना विधीयते। अग्निदेवता अष्टाकपालपुरोडाशः पौर्णमासीकालः एतत्तृतयविशिष्ट भावना विधीयते। अमावास्याकालविशिष्ट भावनापि विधीयते। वाक्यद्वयम् कर्तव्यमत्र। अमावास्यायाञ्च पौर्णमास्याञ्च इत्यस्ति। तत्र आग्नेययागद्वित्वम् इत्येव खण्डदेवाचार्यसिद्धान्तः। पौर्णमास्याम् अमावास्यायाञ्च क्रियमाणः आग्नेययाग एक एव इति वदति पार्थसारथिमिश्रः शास्त्रदीपिकायाम्। परन्तु खण्डदेवाचार्यस्तु आग्नेयद्वित्ववादी वर्तते। तदनुसारेण वाक्यद्वयम् कर्तव्यम्। पौर्णमासीकाल अग्निदेवता पुरोडाशद्रव्य विशिष्टभावना विधीयते। एवमेव अमावास्याकाल अग्निदेवता अष्टाकपालपुरोडाशविशिष्टभावना विधीयते इति वक्तव्यम्। अनन्तरम् विशेषणविधिः कल्प्यते। यागम् उद्दिश्य अग्निदेवता विधीयते, यागम् उद्दिश्य पुरोडाशः विधीयते इति। अष्टाकपालशब्दः पुरोडाशद्रव्यवाचकः इति एतैः वैश्वानरेष्ठ्य अधिकरणे अग्रे प्रतिपादयिष्यते। अर्थात् विशेषणानामपि विधिकल्पनात् प्रथमतः सर्वगुण विशिष्ट यागभावना विधीयते। अनन्तरम् यागम् उद्दिश्य गुणानाम् पृथक् विधानम् इति रीतिः एतैः आश्रीयते। आग्नेयशब्दस्य गुणपरत्वे कः लाभः इति चेत् आग्नेयम् पयः इति एकः यागः उक्तः वर्तते। तत्र अग्निः देवता पयः द्रव्यम्। तस्मिन् यागे
आग्नेय विकृतित्वं वा ऐन्द्रं दधि ऐन्द्रं पयः इति यागद्वयम् उक्तम्। तत्र पयोयागः वर्तते, इन्द्रदेवताक पयोयाग, इन्द्रदेवताक पयोयाग विकृतित्वं वा इति विचारः। तत्र पयोयाग विकृतित्वं इति सिद्धान्तः, कुतः आग्नेयं पयः इति यागे पयः द्रव्यम्, ऐन्द्रं पयः इति वाक्ये इति यागेऽपि पयः द्रव्यम्, द्रव्यसादृश्यं देवतासादृश्यापेक्षया बलवत्। देवतासादृश्यम् यदि चिन्त्यते तर्हि आग्नेययागस्य विकृतिः भवति सः यागः। द्रव्यसादृश्यं यदि चिन्त्यते पयोयागविकृतिः भवति आग्नेयं पयः इति यागः। यदि आग्नेयशब्दः नामधेयं स्यात् तर्हि नामादिदेशः भविष्यति। नामादिदेशस्य उदाहरणम् मासाग्निहोत्रे अग्निहोत्रधर्माणां प्राप्तिः, अग्निहोत्रज्योति इति एकं वाक्यं, तत्र अग्निहोत्रहोमः विधीयते। मासमग्निहोत्रं जुह्वति इति अपरं वाक्यं, तत्रापि अग्निहोत्रं होमः विधीयते। तत्र नाम्ना तत्र अतिदेशः क्रियते, अग्निहोत्रधर्माः मासाग्निहोत्रे नीयन्ते, कुतः नाम ऐक्यं वर्तते इति वदन्ति। अयमेव नामादिदेशः इति, नामादिदेशः सर्वतः बलवान्। आग्नेयं पयः इत्यत्र आग्नेयशब्दः यदि नामधेयं स्यात् तर्हि आग्नेयमिति नाम अत्रापि अस्ति इति कृत्वा आग्नेयस्यैव विकृतिः आग्नेयपयोयागः भविष्यति। पूर्वपक्षे सिद्धान्ते तु आग्नेयः इति तु गुणपरं पदम्, न नामधेयम् इति कृत्वा नामादिदेशः अत्र नास्ति। द्रव्यसादृश्यम् आश्रित्य ऐन्द्रपयोयागधर्माणामेव अतिदेशः इति उच्यते।